कालज्ञानमतन्द्रितैः तोययन्त्रकपालाद्यैर्मयूरनरैः ससूत्ररेणुगर्भैश्च सम्यक् कालं प्रसादयेत् तारताराम्बुसूत्राणि शुल्भतैलजलानि च बीजानि पांसवस्तेषु प्रयोगास्तेऽपि दुर्लभाः ताम्रपात्रमधश्छिद्रं यस्तं कुण्डे मलाम्भसि षष्टिर्जन्त्यहोरात्रे स्फुटं यन्त्रं कपालकम् नरयन्त्रं तथा साधु दिवा च विमले रवौ छाया संसाधनैः प्रोक्तं कालसाधनमुत्तमम् ग्रहनक्षत्रचरितं ज्ञात्वा गोलं च तत्त्वजः ग्रहलोकमवाप्नोति पर्ययेणात्मवान् नरः स्वस्ति श्रीसूर्यसिद्धान्ते ज्योतिषोपनिषदध्यायो नाम त्रयोदशः सर्वं श्रीछाया उषा समेत सवितृ श्री सूर्यनारायण मूर्तिदेवतार्पणमस्तु।